ಲಕ್ಷ್ಮೀಂ ಕ್ಷೀರಸಮುದ್ರ ರಾಜತನಯಾಂ ಶ್ರೀರಂಗಧಾಮೇಶ್ವರಿ தாசீபூத சமஸ்த தேவ வனிதாம் லோகைக தீபாங்குராம் என்று அந்த திருச்சானூர் பத்மாவதி தாயாரை செவித்துக்கொண்டு இன்றைய கல்யாண உற்சவத்தின் நேரடி ஒளிபரப்பின் வர்ணனையாளர் திருமதி ஏ அருணா. இதோ சங்கல்ப மந்திரங்களை தொடர்ந்து விஸ்வக்சேன ஆராதனை சுத்தி புண்ணிய வாசனத்தை சேவிக்க இருக்கிறோம். சதுர்புஜாம் த்விநேத்ராம் சாவராபயகரான்விதாம் அப்ஜத்வயகராம் போஜாம் அபுஜானச சமஸ்திதாம் சசுவர்ண கட்டோபாபியாம் பலாவ்ய மானாம் மகாஸ்ரயம் சர்வாபரண சோபாட்யம் சுப்ரவஸ்தோத்திர ரியகாம் சாமக்ரஹ நாரீபி சேவிதாம் பார்ஸ்வயோர்தவயோ ஆபாதலம்பி வசனாம் கரண்ட மகுட்டாம் பஜே என்று அந்த திருச்சானூர் தாயாரை கருணை மிக்க இரு கண்கள், 4 கரங்கள், 2 கைகளில் தாமரை, 2 கரங்கள் அபய வரதம், தாமரை மலரில் இருப்பவள், 2 யானைகள் போர்க்கலசம் ஏந்தி அபிஷேகம் செய்கின்றன. வெள்ளை உடை, இருபுறமும் சாமரம் ஏந்திய மங்கையுடன் கூடிய இவளை மனமொழி மெய்களாக வணங்குகிறேன். 2 யானைகளுடைய கஜலக்ஷ்மி சாதாரணமாக தென்படும் உருவம். ஸ்ரீ சூக்தத்தின் வர்ணனையே இதற்கு அடிப்படை என்று கூறுகிறார்கள். காந்தியா காஞ்சன சன்னிபாம் ಹಿಮಕರಿ ಪ್ರಜ್ಞೆ ಚತುರ್ಭೀರ್ ಗಜಾನನ ಕಾಮಾನ್ ಸಮರ್ಥಯಂತು ನಃ ದೇವೀರ್ದೇವೈಃ ಸಮಾಭೃತಾಃ ಪಾವಮಾನೇ ಸ್ವಸ್ತ್ಯಯನೇಃ ಸುದುಘಾಹಿಭಿರ್ತಶ್ರುತಃ ಋಷಿಭಿಃ ಸಂಭೃತೋ ರಸಃ ಬ್ರಾಹ್ಮಣೇಷ್ವಮೃತಗಂ ಹಿತಂ ಯೇನ ದೇವಾಃ ಪವಿತ್ರೇಣ ಆತ್ಮಾನಂ ಪುನತೆ ಸದಾ ತೇನ ಸಹಸ್ರಧಾರೇಣ ಪಾವಮಾನ್ಯಃ ಪುನಂತು ಮಾ ಪ್ರಾಜಾಪತ್ಯಂ ಪವಿತ್ರಂ ಶತೋದ್ಯಾಮಗಂ ಹಿರಣ್ಮಯಂ ತೇನ ಬ್ರಹ್ಮವಿದೋ ವಯಂ ಪೂತಂ ಬ್ರಹ್ಮ ಪುಣೇಮಹೇ ಇಂದ್ರಸ್ವನೇತೆ ಸಹ ಮಾ ಪುನಾಥೋ ಸೋಮ ಸ್ವಸ್ತ್ಯಾ ವರುಣಃ ಸಮೇಜ್ಯ ಯಮೋ ರಾಜಾ ಪ್ರವೃಣಾಭಿಃ ಪುನಾತು ಮಾ ಜಾತವೇದಾ ಮೋರ್ಜಯಂತ್ಯಾ ಪುನಾತು ಭೂರ್ಭುವಃ ಸುವಃ ತಚ್ಛಯ್ಯೋರಾವೃಣೇಮಹೇ गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः. सत्यज्योतिष्मागश्च शुक्रश्चारतपाश्चाद्यग्नः हेद्रञ्च अन्याद्रञ्च सद्रञ्च प्रते सद्रञ्च मेतश्च सम्मेतश्च सभाराः ऋतजिच्च सत्यजिच्च सेनजिच्च सुषेणश्च अन्ते मित्रश्च दूरे अमित्रश्च गणः ऋतश्च सत्यश्च ध्रुवश्च धरुणश्च धर्ता च विधारयः एदृक्षास एतादृक्षास ओषणः सदृक्षास प्रते सदृक्षास एताना मितासश्च सम्मेतासो न अद्य सभारसो मरुतो यज्ञ अस्मिन्
स्वतावाग्नश्च प्रघासे च सान्दमनश्च गृहमेधे च रेले च साके च अध्येषे इन्द्रं देवेर्विशो मरुतो नो वर्त्मानो भवन्यथेन्द्रं देवेर्विशो मरुतो नो वर्त्मानो भवन् एवमिमं यजमानं देवेश्च विशो मानुषेश्च नो वर्त्मानो भूयासुः इमग्नस्तनमोर्जस्वन्तं धयापां प्रपेणमग्ने शरीरस्य मध्ये उत्सञ्जुषस्व शतधारमर्वन् समुद्रियज्ञसदनमावेशस्व घृतं मे मिक्षे घृतमस्य यो न घृते श्रुतो घृतं वस्य धाम अनश्वधमावाहमादयस्व स्वाहा कृतं मृषभवक्ष्यहव्यम् समुद्रादोर्मिर्मधो मां उदारदुपाज्ञ सुनासमामृतत्वमानट घृतस्य नाम गुह्यं यदस्ते जिह्वा देवानाममृतस्य नाभिः वयं नाम प्रब्रवामा घृतस्यास्मिन् यज्ञे धारयामा नमोभिः उपब्रह्माश्रृणुच्छस्य माहानं चतुःशृङ्गो वमेद् गौर एतत् चत्वारि शृङ्गात्रयो अस्य पादाद्वेषे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरवेति महोदेवो मर्त्याम् आविवेश त्रिधा हितं पणिभिर्गुह्यमानङ्गवे देवासो घृतमण्डविन्दन् इन्द्र एकज्ञ सूर्य एकं जजानवेनादेकज्ञ स्वधया निष्ठा दक्षुः एता अर्षन्ति हृद्यात्समुद्राच्छतव्रजा विपुनानावचक्षेः घृतस्य धारा अभिचाकशेमिरण्ययो वेतसो मध्या आसाम् सम्यक् स्रावन्ते सरितो नधेना अन्तर्हृदा मनसा पूयमानाः घृतस्य धारा अभिचाकशेमिरण्ययो वेतसो मध्या आसाम् सम्यक् स्रावन्ते सरितो नधेना अन्तर्हृदा मनसा पूयमानाः एते अर्षन्त्योर्मयो घृतस्य मृगा एव क्षिपणो रेषमाणाः सिन्धोरिव प्रार्थनेसो घटासो पातप्रमेयः पतयन्ति यक्पाः घृतस्य धारा अरुषाणवाजे काष्ठाभिन्दन्योर्बभिः पिन्वमाणः अभिप्रावन्तसमने वयोषाः कल्याण्यस्मयमानासो अग्निम् घृतस्य धारा समिधोः न सन्तताजो शाणाहर्यति जातवेदाः कन्या इव वहतु मे तव ओ अञ्जन्जाना अभिचाकषे मे यत्र सोमस्व कन्या इव वहतु मे तव ओ अञ्जन्जाना अभिचाकषे मे वाजस्य नु प्रासवे मातरं महे मदेदिन्नाम वचसा करामहे यस्यामिदं विश्वं भुवनमा विवेश तस्यान्नो देवः साविता धर्मा साविषक्
विश्वे अद्य मरुतो विश्वा ऊते विश्वे भवन्त्वग्नय समिद्धाः विश्वे नो देवा अवसागमन्तो विश्वामस्तु द्रवेणं वाजोः अस्मे वाजो न सप्त प्रतिशश्चतस्रो वा परावताः वाजो न विश्वेर्देवैर्धनसाता इहावतो वाजो न अद्य प्रसोवादिदानं वाजो देवान् ऋतुभिः कल्पयाते वाजो हिमा सर्वा वेरञ्चकार सर्वा आशा वाज पतिर्भवेयम् वाजः पुरस्तादुतमध्यतो नो वाजो देवान् हविषा वर्धयाते वाजो हिमा सर्वा वेरञ्चकार विश्वा आशा वाजपतिर्जयेयम् सम्मासृजामि पयसा पृथिव्या सम्मासृजाम्यद्भिरोषादिभिः सोऽहं भाजग्नसनेयमग्ने पयः पृथिव्यां पय ओषधेषु पयोदि यन्तरिक्षे पयोधोः मयस्वते प्रदिशः सन्तो मह्यम् वाजश्च मे प्रसवश्च मे प्रयादिश्च मे प्रसेदिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे यज्ञेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे शोच मे चित्तं च माधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे यज्ञेन कल्पन्ताम् ओजश्च मे सहश्च महात्मा च मे तनुश्च मे शर्मा च मे वर्मा च मे अङ्गानि च मे स्थेनि च मे परोज्ञेषु च मे शरीराणि च मायुश्च मे जरा च मे यज्ञेन कल्पन्ताम् ज्येष्ठ्यं च माधिपत्यं च मे मन्युश्च मे भामश्च मे अमश्च मे अम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्षिमा च मे द्राघिमा च मे वृद्धं च मे वृद्ध्यश्च मे यज्ञेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे यज्ञेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे स्वपथ्यं च मे शुद्धं च मरुध्यश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे यज्ञेन कल्पन्ताम् गन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे शेरं च मे लयश्च मे सोश्च मे प्रशोश्च मे यज्ञेन कल्पन्ताम् शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रवेणं च मे भद्रं च मे श्लेयश्च मे पशेयश्च मे यज्ञेन कल्पन्ताम् श्रुतश्च मे समसाश्च मे वायुव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिशवाणे च मे पोतभृच्च माधवनीयश्च मे
वेदिश्च मे बर्हिश्च मे स्वगाकारश्च मे बभृतश्च मे यज्ञेन कल्पन्ताम् चित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे शयनञ्च मे सोषाश्च मे सुदिनञ्च मे यज्ञेन कल्पन्ताम् रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे कुयावञ्च मे क्षेदञ्च मे अन्नञ्च मे क्षुश्च मे यज्ञेन कल्पन्ताम् गृहयश्च मे यवाश्च मे भाषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गावश्च मे नावश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्ताम् अश्माश्च मे मृत्तिकाश्च मे गिरयश्च मे पर्वताश्च मे शिखाताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीशञ्च मे त्रपोच मे श्यामञ्च मे लोकञ्च मे यज्ञेन कल्पन्ताम् अग्निश्च म आपश्च मे विरुधश्च म ओषधयश्च मे कृष्णपत्याश्च मे ग्राम्याश्च मे पशवा आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे यज्ञेन कल्पन्ताम् वसो च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे यामश्च मे इत्या च मे गतिश्च मे यज्ञेन कल्पन्ताम् अग्नश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे पष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वेः च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे योश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे रश्मिश्च मे दाभ्यश्च मे धीपतिश्च मे उपाग्नेश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे यज्ञेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुततीयश्च मे नित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हार्योजनश्च मे यज्ञेन कल्पन्ताम् श्रुतश्च मे समसाश्च मे वायुव्यानि च मे द्रोणकलशश्च मे रावाश्च मे दिशवने च मे भूतभृश्च माधवनीयश्च मे वेदिश्च मे बर्हिश्च मे स्वगाकारश्च मे बभृतश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिदिश्च मे तिथिश्च मे द्यौश्च मे अङ्गुलयशक्पादयो दिशश्च मे यज्ञेन कल्पन्ताम् परतञ्च मरुतवश्च मे संवत्सरश्च मे तपश्च मे अहोरात्रे ओर्वक्षे वे बृहद्रथन्तरे च मे यज्ञेन कल्पन्ताम् एकाः च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पंचदश च मे सप्तदश च मे नवदश च मे नवदश च एक विज्ञासदिश्च एक विज्ञासदिश्च मे त्रयोः विज्ञासदिश्च मे यज्ञेन कल्पन्ताम्
லக்ஷ்மியே நமஹ. தாயாருடைய திருக்கல்யாண மகோத்சவத்திலே விஸ்வக்சேன் ஆராதனை, சுத்தி புண்ணியாவாஜனம், ரக்ஷா பூஜை, ரக்ஷாபந்தன கைங்கரியத்தை சேவித்துக்கொண்டு இதோ இப்பொழுது மகா சங்கல்பம், கன்னியாதானம் கைங்கரியங்களை சேவிக்க இருக்கிறோம். இரு கரங்கள் அபய வரதம், தாமரையில் வீற்றிருப்பவள், மலர் தோரணங்களால் சூழப்பட்டவள், அழகெல்லாம் ஒருங்கே அமைந்தவள், மஞ்சள் நிற ஆடை தரித்தவள், எழில்மிக்க மகுடம் சூடியவள், இரு புறமும் தீப சக்திகளை உடையவள், இத்தகைய ஆதிலக்ஷ்மியை நான் சேவிக்கிறேன் என்கிறார். இந்த லக்ஷ்மியானவள் அஷ்டலக்ஷ்மிகளாக விசேஷமாக எல்லோரையும் அனுகிரகிக்கும் இந்த பத்மாவதி தாயார் இதோ இங்கே திருச்சானூரிலே கஜலக்ஷ்மியாக அவதாரம் எடுத்து நம்மை காப்பாற்றிக் கொண்டிருக்கிறாள். தை மாதம் தை அமாவாசை, மௌனி அமாவாசை என்றும் சொல்லுவார்கள். பூராடம் நட்சத்திரம் புதன்கிழமை விசேஷமான இந்த நன்னாளிலே தாயாருடைய திருக்கல்யாண மகோத்சவத்தை நேரடி ஒளிபரப்பில் சேவித்துக் கொண்டிருக்கிறோம். ஜட்டா மகுட்ட சம்புக்தாம் ஸ்திதாசக சமன்விதாம் அபயம் கட்கம் சைவபூர்ண கும்பம் புஜந்தயே கஞ்சகம் சந்திரவீரம் சந்தவீரம் த சௌக்கியம் மௌக்திகம் ஷாபி தாரிணம் தீபசாமர நாரீபி சேவிதாம் பார்ஸ்வயோர்த்வயோ பாலசேனா நிசங்காசேச கருணாம் பூரிதானனாம் மகாரஞ்சம் சந்தானலக்ஷ்மி இஷ்டார்த்த சித்தையே என்று கைகளில் பூரண கும்பமும் கங்கணமும் அபய வரத முத்திரைகளுடன் கொண்டவள், தீபமும் சாமரமும் ஏந்திய பெண்களால் இரு புறமும் வணங்கப்படுபவள், மடியில் குழந்தைகளை வைத்திருப்பவளை, அத்தகைய சந்தான லக்ஷ்மியை சேவிக்கிறேன். அதாவது அஷ்டலக்ஷ்மிகளில் ஒவ்வொரு லக்ஷ்மியாக வர்ணித்து கொண்டு இப்பொழுது சந்தான லக்ஷ்மியை சேவித்தோம். அடுத்ததாக தனலக்ஷ்மி. கிரீட மகுட்டோபேதாம் ஸ்வர்ண வர்ண சமன்விதாம் சர்வாபரண சம்யுக்தாம் சுகாசன சமன்விதாம் பரிபூர்ண ச கும்பம் ச தக்ஷணேன கரணேது சக்ரம் பாணம் தாம்பூலம் ததா வாமகரேண து சங்கம் பத்மம் ச சாபம் ச கண்டிகாமபி தாரிணாம் சதகஞ்ச சுகீம் ஸ்வாஹா பிரஜாபதயே ஸ்வாஹா யந்தேரான் மித்ராய யந்தாசியமானஹ ஊர்ஜே த்வா விஷ்டே த்வா பிரஜானாம் த்வாதிபத்யாய ஆயுர்யஜ்ஞேன கல்பதாம் பிராணோ யஜ்ஞேன கல்பதாம் சக்ஷுர்யஜ்ஞேன கல்பதாம் ஸ்ரோத்ரைः யஜ்ஞேன கல்பதாம் வாக்யஜ்ஞேன கல்பதாம் மனோः யஜ்ஞேன கல்பதாம் ஆத்மா யஜ்ஞேன கல்பதாம் पृष्ठं यज्ञेन कल्पतां ब्रह्म यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां स्वर यज्ञेन कल्पतां स्तोमश्च यजश्च रक्तसाम च बृहच्च रथन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापते प्रजा अभूम वेद स्वाहा यत् आकूतादित्या कूतात् समसुस्रोदिति सम् असुस्रोत् हृदः वा मनसः वा संभृतमिति संभृतं चक्षुषः वा तम् अनुप्रेति इहि सुकृतस्येति सुकृतस्य लोकं यत्र ऋषयः प्रथमजा इति प्रथमजाः ये पुराणाः एतं सधस्थेति सधास्थ परीति ते ददामि यम् आवहादित्या आवहात् शेवधिमिति शेवाधिम्
जातवेदा इति जाता वेदाः अन्वागन्तेत्यनु आगन्ता यज्ञपतिरिति यज्ञापतिः वः अत्र तं स्म जानीत परमे व्योमन्निति विओमन् जानीतात् एनं परमे व्योमन्निति विओमन् देवाः सधस्थ इति सधास्थाः विदा रूपम् अस्य यत् आगच्छादित्या आगच्छात् पथिभिरिति पथिभिः देवयानैरिति देवयानैः इष्टापूर्ते इति इष्टापूर्ते कृणुतात् आविः अस्मै सम्प्रेति च्यवध्वम् अन्विति सम्प्रेति यात अग्ने पथः देवयानानिति देवयानान् कृणुध्वम् अस्मिन् सधस्थ इति सधास्थे अधीति उत्तरस्मिन्नित्युत्तरस्मिन् विश्वे देवाः यजमानः च सीदता प्रस्तरेणेति प्रस्तरेण परिधिनेति परिधिना सृचा वेद्या च बर्हिषा ऋचा इमं यज्ञं नः वः सुवः देवेषु गन्तवे यत् इष्टं यत् परादानमिति परादानं यत् दत्तं या च दक्षिणा तत् अग्निः वैश्वकर्मण इति वैश्वकर्मणः सुवः देवेषु नः दधत् येन सहस्रं वहसि येन अग्ने सर्ववेदसमिति सर्ववेदसं तेन इमं यज्ञं नः वः सुवः देवेषु गन्तवे येन अग्ने दक्षिणाः युक्ताः यज्ञं वहन्ति ऋत्विजः तेन इमं यज्ञं नः वः सुवः देवेषु गन्तवे येन अग्ने सुकृत इति सुकृतः पथा मधो ओहो धारा आह व्यानशुरिति वि आनशुः तेन इमं यज्ञं नः वः सुवः देवेषु गन्तवे यत्र धारा आह अनपेता इत्यनपा इताः मधो ओहो घृतस्य च याः तत् अग्निः वैश्वकर्मण इति वैश्वकर्मणः सुवः देवेषु नः दधत् याः ते अग्ने समिध इति समिधः यानि धामा या जिह्वा जातवेद इति जातवेदः यः अर्चिः ये ते अग्ने मेडयः ये इन्दवः तेभिः आत्मानं चिनुहि प्रजानन्निति प्रजानन् उत्सन्न यज्ञ इत्युत्सन्न यज्ञः वै एषः यत् अग्निः किं वा अह एतस्य क्रियते किं वा न यत् वै अध्वर्युः अग्नेः छिन्वन् अन्तरेतीत्यन्तः एति आत्मनः वै तत् अन्तः एति याः ते अग्ने समिध इति समिधः यानि धामा इति आह एषा वै अग्नेः स्वयं चितिरिति स्वयं चितिः अग्निः एव तत् अग्निं छिनोति न अध्वर्युः आत्मनः अन्तः एति चतस्रः आशा आह प्रेति चरन्तु अग्नयः इमं नः यज्ञं नयतु प्रजानन्निति प्रजानन् घृतं पिन्वन् अजरं सुवीरमिति सुवीरं ब्रह्म समिदिति सम् इत् भवति आहुतीनामित्याहुतीनाम् सुवर्गायेति सुवहागाय वै एषः लोकाय उपेति धीयते यत् कूर्मः चतस्रः आशा आह प्रेति चरन्तु अग्नयः इति आह दिशः एव एतेन प्रेति जानाति इमं नः यज्ञं नयतो प्रजानन्निति प्रजानन् इति आह सुवर्गस्येति सुवहागस्य लोकस्य अभिनीत्या इत्यभिनीत्यै ब्रह्म समिदिति सम् इत् भवति आहुतीनामित्याहुतीनाम् इति आह ब्रह्मणा वै देवाः सुवर्गमिति सुवहागम् लोकम् आयन् यत् ब्रह्मण्वत्येति ब्रह्मण्वत्या उपदधातीत्युपदधाति ब्रह्मणा एव तत् यजमानः सुवर्गमिति सुवहागम् लोकम् एति प्रजापतिरिति प्रजापतिः वै एतम्
ज्यैष्ठ्यकाम इति ज्यैष्ठ्य कामः नीति अधत्ता ततः वै सः ज्यैष्ठ्यम् अगच्छत् यः एवं विद्वान् अग्निं छिनुते ज्यैष्ठ्यम् एव गच्छति। मयि गृह्णामि अग्रे अग्निं राजः पोषाय प्रजापतिरिति प्रजापतिः वै एषः यत् अग्निः तस्य प्रजा इति प्राजाः पशवः छन्दागंसि रूपं सर्वान् वर्णान् इष्टकानां कुर्यात् रूपेण एव प्रजामिति प्राजां पशून् छन्दागंसि अवेति रुन्धे अथो इति प्रजाभ्य इति प्राजाभ्यः एव एनं पशुभ्य इति पशुभ्यः छन्दोभ्य इति छन्दःभ्यः अवरुध्येत्यवरुध्य छिनुते मयि गृह्णामि अग्रे अग्निं राजः पोषाय सुप्रजास्त्वायेति सुप्रजाः त्वाय सुवीर्यायेति सुवीर्याय मयि प्रजामिति प्राजां मयि वर्चः दधामि अरिष्टाः स्याम तनुवा सुवीरा इति सुवीराः यः नः अग्निः पितरः हृत्स्विति हृतु सु अन्तः अमर्त्यः मर्त्यान् आविवेशेत्य आविवेशातम् आत्मन् परीति गृह्णीमहे वयं मा सह अस्मान् अवहायेत्यवहाय परेति गात् यत् अध्वर्युः आत्मन् अग्निम् अगृहीत्वा अग्निं छिनुयात् यः अस्य स्वः अग्निः तम् अपीति यजमानाय छिनुयात् अग्निं खलु वै पशवः अनु उपेति तिष्ठन्ते अपक्रामुका इत्यपक्रामुकाः अस्मात् पशवः स्युः मयि गृह्णामि अग्रे अग्निम् इति आह आत्मन् एव स्वम् अग्निं दाधार न अस्मात् पशवः अपेति क्रामन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् मृत् च आपः च अग्नेः अनाद्यम् अथ कस्मात् मृदा च अद्भिरित्यत्भिः च अग्निः क्षीयते इति यत् अद्भिरित्यत्भिः संयौतीति संयौति आपः वै सर्वाः देवताः देवताभिः एव एनं समिति सृजति यत् मृदा छिनोति इयं वै अग्निः वैश्वानरः अग्निना एव तत् अग्निं छिनोति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् मृदा च अद्भिरित्यत्भिः च अग्निः क्षीयते अथ कस्मात् अग्निः उच्यते इति यत् छन्दोभिरिति छन्दःभिः छिनोति अग्नयः वै छन्दागुंसि तस्मात् अग्निः उच्यते अथो इति इयं वै अग्निः वैश्वानरः यत् मृदा छिनोति तस्मात् अग्निः उच्यते हिरण्येष्टका इति हिरण्या इष्टकाः उपेति दधाति ज्योतिः वै हिरण्यं ज्योतिः एव अस्मिन् दधाति अथो इति तेजः वै हिरण्यं तेजः एव आत्मन् धत्ते यः वै अग्निं सर्वतोमुखमिति सर्वतः मुखं छिनुते सर्वासु प्रजास्विति प्राजासु अन्नम् अत्ति सर्वाः दिशः अभीति जयति गायत्रीं पुरस्तात् उपेति दधाति त्रिष्टुभं दक्षिणतः जगतीं पश्चात् अनुष्टुभमित्यनुस्तुभम् उत्तरत इत्युत्तरतः पङ्क्तिं मध्ये एषः वै अग्निः सर्वतोमुख इति सर्वतः मुखः तं यः एवं विद्वान् छिनुते सर्वासु प्रजास्विति प्राजासु अन्नम् अत्ति सर्वाः दिशः अभीति जयति अथो इति दिशि एव दिशं प्रेति वयति तस्मात् दिशि दिक् प्रोतेति प्रा उत प्रजापतिरिति प्रजापतिः अग्निम् असृजता सः अस्मात् सृष्टः
प्राङ् प्रेति अद्रवत् तस्मै अश्वं प्रतीति आस्यत् सः दक्षिणा एति अवर्तत तस्मै वृष्णिं प्रतीति आस्यत् सः प्रत्यङ् एति अवर्तत तस्मै ऋषभं प्रतीति आस्यत् सः उदङ् एति अवर्तत तस्मै बस्तं प्रतीति आस्यत् सः ऊर्ध्वः अद्रवत् तस्मै पुरुषं प्रतीति आस्यत् यत् पशुशीर्षाणीति पशुशीर्षाणि उपदधातीत्युपदधाति सर्वतः एव एनम् अवरुध्येत्यवरुध्या चिनुते एताः वै प्राणभृत इति प्राणभृतः चक्षुष्मतीः इष्टकाः यत् पशुशीर्षाणीति पशुशीर्षाणि यत् पशुशीर्षाणीति पशुशीर्षाणि उपदधातीत्युपदधाति ताभिः एव यजमानः अमुष्मिन् लोके प्रेति अनिति अथो इति ताभिः एव अस्मै इमे लोकाः प्रेति भान्ति मृदा अभिलिप्येत्यभिलिप्य उपेति दधाति मेध्यत्वायेति मेध्यात्वाय पशुः वै एषः यत् अग्निः अन्नं पशवः एषः खलु वै अग्निः यत् पशुशीर्षाणीति पशुशीर्षाणि यं कामयेत कनीयः अस्य अन्नं स्यात् इति सन्तरामिति संतराम् तस्य पशुशीर्षाणीति पशुशीर्षाणि उपेति दध्यात् कनीयः एव अस्य अन्नं भवति यं कामयेत समावत् अस्य अन्नं स्यात् इति मध्यतः तस्य उपेति दध्यात् समावत् एव अस्य अन्नं भवति यं कामयेत भूयः अस्य अन्नं स्यात् इति अन्तेषु तस्य व्युदूह्येति वि उदूह्य उपेति दध्यात् अन्ततः एव अस्मै अन्नम् अवेति रुन्धे भूयः अस्य अन्नं भवति स्तेगान् दग्गिष्ट्राभ्यां मण्डूकान् जम्भेभिः आदकां खादेन ऊर्जं सगं सूदेनेति संसूदेन अरण्यं जाम्बीलेन मृदं बर्स्वेभिः शर्कराभिः अवकाभिः शर्कराम् उत्सादेनेत्युत्सादेन जिह्वाम् अवक्रन्देनेत्यवक्रन्देन तालुं सरस्वतीं जिह्वाग्रेणेति जिह्वा अग्रेण संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयोमसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वनातपग्यस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
అతివ జౌవనమురాయలకు పెట్టని కోటపతి మదన సుఖరాజ్య భారంబు నిలుపా పతి మదన సుఖరాజ్య భారంబు నిలుపా అలివేణి ధమ్మిల్ల మంధకారపు భూమి కలికి రమణునకునే కథమొసగను అలివేణి ధమ్మిల్ల మంధకారపు భూమి కలికి రమణునకునే కథమొసగను కొలతికి బాహువులు పువ్వు నీగెల కొనలు కొలసి ప్రాణేశువల కొలల తలబెనచ కొలతికి బాహువులు పువ్వు నీగెల కొనలు కొలసి ప్రాణేశువల కొలల తలబెనచ అతివ జౌవనమురాయలకు పెట్టని కోటపతి మదన సుఖరాజ్య భారంబు నిలుపా పతి మదన సుఖరాజ్య భారంబు నిలుపా పంకజానన రూపు బంగారులో నిక్కు వెంకటేశ్వరు సిరులు వెదచల్లగా పంకజానన రూపు బంగారులో నిక్కు వెంకటేశ్వరు సిరులు వెదచల్లగా చింక చూపుల చెలియ చేత మదనుని చేత ఇంకాన తనిని మోహించజేయగను చింక చూపుల చెలియ చేత మదనుని చేత ఇంకాన తనిని మోహించజేయగను
आजं हनूभ्यामिति हनूभ्याम् अपह आस्येन आदित्यान् श्मश्रुभिरिति श्मश्रुभिः उपयाममित्युपयामम् अधरेण ओष्ठेन सत् उत्तरेणेत्युत्तरेण अन्तरेण अनुकाशमित्यनुकाशम् प्रकाशेनेति प्राकाशेन बाह्यं स्तनयुत्नुं निर्बाधेनेति निबाधेन सूर्याग्नि इति सूर्य अग्नि चक्षुर्भ्यामिति चक्षुः भ्यां विद्युताविति विद्युतौ कनानकाभ्याम् अशनिं मस्तिष्केन बलं मज्जभिरिति मज्जाभिः कूर्मान् शफैः अच्छलाभिः कपिञ्जलान् सामकुष्ठिकाभिः जवं जङ्घाभिः अगदं जानुभ्यामिति जानुभ्यां वीर्यं कुहाभ्याम् भयं प्रचालाभ्यामिति प्राचालाभ्यां गुहाम् उपपक्षाभ्यामित्युपपक्षाभ्याम् अश्विनौ अगुंसाभ्याम् अदितिं शीर्ष्णा निरृतिमिति निहिरितिं निर्जाल्मकेनेति निजाल्मकेन शीर्ष्णा योक्त्रं गृध्राभिः युगम् आनतेनेत्यानतेन चित्तं मन्याभिः संक्रोशानिति संक्रोशान् प्राणैरिति प्राणैः प्रकाशेनेति प्राकाशेन त्वचं पराकाशेनेति पराकाशेन अन्तरां मशकान् केशैः इन्द्रं स्वपसेति सुअपसावहेन बृहस्पतिं शकुनिसादेनेति शकुनिसादेन रथम् उष्णिहाभिः मित्रावरुणाविति मित्रावरुणौ श्रोणीभ्यामिति श्रोणीभ्याम् इन्द्राग्नि इति इन्द्र अग्नि शिखण्डाभ्याम् इन्द्र बृहस्पति इति इन्द्र बृहस्पति ऊरुभ्यामित्यूरुभ्याम् इन्द्र विष्णु इति इन्द्र विष्णु अष्ठीवद्भ्यामित्यष्ठीवत्भ्याम् सवितारं पुच्छेन गन्धर्वान् शेपेन अप्सरसः मुष्काभ्याम् पवमानं पायुना पवित्रं मित्याक्रमणं स्थूराभ्यां प्रतिक्रमणमिति प्रतिक्रमणं कुष्ठा ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीदुषण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुक्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा जयलक्ष्मी वरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै
హరికి బెరసితివమ్మా అమ్మా జయలక్ష్మి వరలక్ష్మి సంగ్రామ వీరలక్ష్మి ప్రియురాలవై హరికి బెరసితివమ్మా పాలజల నిధిలోని పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ మేలిమి తామిరలోని మిన్సువాసన పాలజల నిధిలోని పసనైన మీగడ మేలిమి తామిరలోని మిన్సువాసన నీలవర్ణునురముపై నిండిన నిధానమవై నీలవర్ణునురముపై నిండిన నిధానమవై ఏలేవు లోకములు మమ్మేలవౌమా ఏలేవు లోకములు మమ్మేలవౌమా అమ్మా జయలక్ష్మి వరలక్ష్మి సంగ్రామ వీరలక్ష్మి ప్రియురాలవై హరికి బెరసితివమ్మా
सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ